श्री गुरुभ्यो नमः हरिः ॐ। कैंटो 12 द एज ऑफ डिटीरियोरेशन चैप्टर 6 महाराजा परीक्षित पासस अवे। सूत उवाच ये तन्निशं यमुनिना पिहितं परीक्षेद व्यासात्मजेन निखिलात्मदृशा समेन तत्पादमूलम् उपसृत्य न तेन मूर्ध्ना पद्माञ्जलिस्तमिदमाह स विष्णुरातः राजोवाच सिद्धोऽस्म्यनुगृहीतोऽस्मि भवता करुणात्मना श्रावितो यच्च मे साक्षात् अनादिनिधनो हरिः नात्यद्भुतम् अहं मन्ये महताम् अच्युतात्मना अग्नेषु तापतप्तेषु भूतेषु यद् अनुग्रहः पुराण संहितां येताम् अश्रौष्म भवतो वयम् यस्यां कलुत्तम श्लोको भगवान् अनुवर्ण्यते भगवंस्तक्षका दिव्यो मृत्युभ्यो न बिभेम्यहम् प्रविष्टो ब्रह्म निर्वाणम् अभयं दर्शितं त्वया अनुजानीहि मां ब्रह्मन् वाचं यच्चां यदोक्षजे मुक्तकामाशयं चेतः प्रवेश्य विसृजां यसून् अज्ञानं च निरस्तं मे ज्ञानविज्ञाननिष्ठया भवता दर्शितं क्षेमं परं भगवत पदम् सूत उवाच इत्युक्तस्तम् अनुज्ञाप्य भगवान् पादरायणिः जगाम भिक्षुभिः साकं नरदेवेन पूजितः परीक्षित् अपि राजर्षिर् आत्मन्यात्मानमात्मना समादाय परं दद्या वस्पन्दा सुर्यतातरुः प्राग्भूले बर्हिष्यासीनो कन्काकूल उदन्मुखः ब्रह्मभूतो महायोगी निःसङ्गश्चिन्न संशयः तक्षक प्रहितो विप्राः क्रुद्धेन द्विजसूनुना हन्तु कामो नृपं गच्छन् तदर्श पति कश्यपं तं तर्पयित्वा द्रविणैर्निर्पत्य विषहारिणं द्विजरूप प्रतिच्छन्नः कामरूपोदशनृपम् ब्रह्मभूतस्य राजर्षेर्देहो हि गरलाग्निना बभूव भस्मसात् सद्यः पश्यतां सर्वदेहिनां हाहाकारो महान् आसीद् भुविके दिक्षु सर्वतः विस्मिता ह्यभवन् सर्वे देवासुरनरादयः देवदुन्दुभयो नेदुर्गन्धर्वाप्सरसो जगुः वपृषु पुष्पवर्षाणि
विबुदा साधुवादिनः जनमे जयस्व पितरम् श्रुत्वा तक्षक भक्षितम् यता जुहाव संक्रुद्धो नागान् सत्रे सहद्विजैः सर्पसत्रे समिद्दाग्नौ दह्यमानान् महोरगान् दृष्ट्वेन्द्रं वयसं विघ्नस्तक्षकशरणं ययौ अपश्यं तक्षकं तत्र राजा परीक्षितो द्विजान् उवाच तक्षक कस्मान् न दह्येतो रगादमः तं गोपायति राजेन्द्र शक्रशरणमागतम् धेन संस्तम्भितः सर्प तस्मान्नाग्नौ पतत्यसौ परीक्षित इति श्रुत्वा प्राहर्त्विज उदारधीः सहेन्द्रस्तक्षको विप्रा नाग्नौ किम् इति पात्यते तच्छ्रुत्वा जुहुवुर्विप्राः सहेन्द्रं तक्षकं मके तक्षकाशूपतस्वेह सहेन्द्रेण मरुत्वता इति ब्रह्मोदिताक्षेपैः स्थानात् इन्द्रप्रचालितः बभूवः सम्भ्रान्तमतिः सविमानः स तक्षकः तं पतन्तं विमानेन सह तक्षकमम्बरात् विलोक्यान्गिरसप्राह राजानं तं बृहस्पतिः नैषत्वया मनुष्येन्द्र पदम् अर्हति सर्पराट् अनेन पीतम् अमृतम् अथवा अजरामरः जीवितं मरणं जन्तोर्घतिस्वेनैव कर्मणा राजंस्ततोऽन्यो नास्त्यस्य प्रदाता सुखदुःखयोः सर्पचौरग्निविद्युद्भ्यः क्षुत्रव्याद्यादिभिर्नृप पञ्चत्वं रुच्यते जन्तुर् हुन्त आरब्धकर्म तत् तस्मात् सत्रम् इदं राजन् संस्तीयेता विचारिकम् सर्पा अनागसो दग्धा जनैर्दिष्टं हि भुज्यते सूत उवाच इत्युक्त सततेत्याह महर्षेर्मानयन् वचः सर्पसत्राद् उपरतः पूजयाम् आस वाक्पतिम् सैषा विष्णोर्महामाया वाद्यया लक्षणायया मुह्यन्त्यस्यैवात्मभूता भूतेषु गुणवृत्तिभिः न यत्र धम्भीत्यभया विराजिता मायात्मवादे सकृधात्मवादिभिः न यद्विवादो विविदस्तथाश्रयो मनश्च सङ्कल्पविकल्पवृत्तियेत् न यत्र सृज्यं सृजथो भयोपरम् श्रेयश्च जीवस्त्रिभिरन्वितस्त्वहम् तदेतदुत्सादितभाग्यभादकम् निषिद्य चोर्मीन् विरमेत तन्मुनिः परं पदं वैष्णव मामनन्ति तद् यन्नेति नेतीत्यतदुत्सिसृक्ष्णवः विसृज्य धौरात्म्यमनन्यसौहृदा हृदोपगुह्या वसितं समाहितैः तदेतद् अधिगच्छन्ति विष्णोर्यत्परमं पदम् अहं ममेति दौर्जन्यं
नयेषां देहगेहजम् अतिबाधां स्थितिक्षेत नापमन्येत कञ्चन न चेमं देहमाश्रित्य वैरं कुर्वीत केनचित् नमो भगवते तस्मै कृष्णाय कुण्ठमेधसे यत्पादाम्बुरुहत्यानात् संहिताम् अद्यगाम् इमाम् श्रीशौनक उवाच पैलादिपर्व्यासशिष्यैर्वेदाचार्यैर्महात्मभिः वेदाश्च कथिता व्यस्ता एतत्सौम्यापि देहिनः सूत उवाच समाहितात्मनो ब्रह्मन् ब्रह्मणः परमेष्टिनः हृद्याकाशात् अपुन्नादो वृत्तिरोदाद्विभाव्यते यत् उपासनया ब्रह्मन् योगिनो मलमात्मनः द्रव्यक्रियाकारकाख्यम् भूत्वा यान्त्यपुनर्भवम् ततो भूत्रिवृदोङ्कारो यो व्यक्तप्रभवस्वराट् यत्तल्लिङ्गं भगवतो ब्रह्मणः परमात्मनः शृणोति य इमं स्फोटम् सुप्तश्रोत्रे च शून्यदृक् येन वाग्यज्यते यस्य व्यक्तिराकाश आत्मनः स्वधाम्नो ब्रह्मणः साक्षाद् वाचकः परमात्मनः स सर्वमन्त्रोपनिषद् वेदबीजं सनातनम् तस्य ह्यासंस्त्रयो वर्णा आकाराद्या भृगुद्वः दार्यन्ते यैस्त्रयो बाबा गुणनामार्तवृत्तयः ततोऽक्षरसमाम्नायम् असृजद्भगवान् अजः अन्तस्तोष्मस्परस्पर्श ह्रस्वदीर्घादिलक्षणम् तेनासौ चतुरो वेदांश चतुर्भिर्वदनैर्विभुः सव्याहृतिकांसोंकारां चातुर्होत्र विवक्षया पुत्रान् अध्यापयत्तांस्तु ब्रह्मऋषीन् ब्रह्मकोविदान् ते तु धर्मोपदेष्टारः स्वपुत्रेभ्यः समादिशन् ते परम्परया प्राप्तास्तत्तच्छिष्यैर्द्रुतव्रतैः चतुर्युगेष्वतव्यस्ता वापरातौ महर्षिभिः क्षीणायुषक्षीणसत्त्वान् दुर्मेदान् वीक्ष्य कालतः वेदान् ब्रह्मर्षयो व्यस्यन् हृदिस्ताच्युतचोदिताः अस्मिन् अभ्यन्तरे ब्रह्मन् भगवान् लोकभावनः ब्रह्मेशाद्यैर्लोकपालैर्याचितो धर्मगुप्तये पराशरात् सत्यवत्याम् अंशांशकलया विमुः अवतीर्णो महाभाग वेदं चक्रे चतुर्विदं ऋग् अथर्वयजुस्साम्ना राशीर्वुद्धृत्य वर्गशः चतस्रः संहिताश्चक्रे मन्त्रैर्मणिगणा इव तासां सच्छतुरः शिष्यान्
उपाहूय महामतिः एकैकां संहितां ब्रह्मन् एकैकस्मै ददौ विभुः पैलाय संहितां आद्यां बह्वृचाख्याम् उवाचः वैशम्पायन संज्ञाय निगदाख्यं यजुर्गणम् साम्नां जैमिनये प्राह तथा चन्दोग संहिताम् अतर्वाङ्गिरसीं नाम स्पशिष्याय सुमन्तवे हैलस्व संहिताम् ऊचे इन्द्रप्रमितये मुनिः बाष्कलाय च सोऽप्याह शिष्येभ्यः संहितां स्वकाम् चतुर्दाव्यस्य बोध्याय याज्ञवल्क्याय भार्गव पराशरायाग्निमित्र इन्द्रप्रमितिरात्मवान् अध्यापयत् संहितां स्वाम् माण्डुकेयं ऋषिं कविम् तस्य शिष्यो देवमित्रः सौपर्यादिव्य ऊचिवान् शाकल्यस्तत्सुत स्वां तु पञ्चताव्यस्य संहितां वात्स्यमुद्घलशालीय भोकल्यशिशिरेष्वदात् जातु कर्ण्यश्च तच्छिष्यः सनिरुक्तां स्वसंहितां बालकपैलजाबाल विरजेभ्यो ददौ मुनिः बाष्कलिप्रतिशाकाव्यो बालकिल्यज्ञसंहितां चक्रे बालाय निर्पद्यः काशारश्चैव तां ददुः बह्वृचा संहिता ह्येता ये बिर्ब्रह्मर्षिभिर्द्रुताः श्रुत्वै तच्छन्दसां व्यासं सर्वपापै प्रमुच्यते वैशम्पायनशिष्या वै चरकाद्वर्यवोपवन् यच्छेरुर्ब्रह्महत्यां हा क्षपणं स्वगुरोर्व्रतम् याज्ञवल्क्यश्च तच्छिष्य आहाहो भगवन् कियते चरितेनाल्पसाराणां चरिष्येऽहं सुदुश्चरम् इत्युक्तो गुरुरप्याह कुपितो यायलं त्वया विप्रावमन्त्राशिष्येण मददीतं त्यजाश्विति देवरातसुतः सोऽपि छर्दित्वा यजुषां गणम् ततो गतोतमुनयो तद्दृशुस्तान् यजुर्गणान् यजूंषिद्धित्तिरा भूत्वा तल्लोलुपतया ददुः तैत्तिरीया इति यजुः शाका आसन् सुपेशलाः याज्ञवल्क्यस्ततो ब्रह्मं छन्दांस्यधिगवेशयन् भुरोर्अविद्यमानानि सूपतस्तेऽर्कमीश्वरम् श्रीयाज्ञवल्क्य उवाच ॐ नमो भगवते आदित्याय किल जगताम् आत्मस्वरूपेण कालस्वरूपेण चतुर्विधभूतनिकायानां ब्रह्मादिस्तम्भपर्यन्तानां अन्तर्हृदयेषु बहिरपि चाकाश इवोपाधिनाव्यपदीयमानो भवान् एक एव क्षणलवनिमेषावयवोपचित
संवत्सर गणेनापाम आदान विसर्गाप्याम इमाम लोकयात्राम अनुवहति यदुह बाब विभुदर्शब सवितर अतस्तपत्यनुसवनम अहर अहर आम्नाय विदिनापदृष्टमानानाम अखिल दुरित वृजिन बीजाव वर्जन भगवत समपिदी महितपन मंडलम यह वावस्तिर चरनिकराणाम निज निकेतनानाम मन इंद्रियासु गणान अनात्मन स्वयमात्मान्तर्यामि प्रचोदयति यजेवेमं लोकम् अतिकरालवदनान्धकार संज्ञाजगर ग्रहगिलितं मृतकं गिव विचेतनम् अवलोक्यानुकम्पया परमकारुणिक ईक्षयैवोत्ताप्याहर् अहर् अनुसवनम् श्रेयसि स्वधर्माख्यात्मावस्थाने प्रवर्तयति अवनिपतिरिवा साधूनां भयम् उदीरयन् अटति परित आशापालैस्तत्र तत्र कमलकोशाञ्जलिभिरुपहृतार्हणः अतः भगवंस्तव चरण नलिन युगलं त्रिभुवन गुरुभिरभिवन्दितम् अहम् अयातयाम यजुष्काम उपसरामीति स्तुत उवाच एवं स्तुतः स भगवान् वाजिरूपधरो रविः यजुंष्य यातयामानि मुनये तत्प्रसादितः यजुर्भिरकरोच्चाका दश पञ्चशतैर्विभुः जगृहुर्वाजसंन्यस्ताः काण्वमद्यन्तिनादयः जैमिने समगस्यासीत् सुमन्तुस्तनयो मुनिः सुत्वां स्तुतत्सुतस्ताभ्याम् एकैकां प्राह संहिताम् सुकर्मा चापि तच्चिष्यः सामवेदतरोर्महान् सहस्रसंहिता वेदम् चक्रेसाम्नां ततो द्विज हिरण्यनाभकौशल्यः पौष्यञ्जिश्च सुकर्मणः शिष्यौ जगृहतुश्चान्य आपन्त्यो ब्रह्मवित्तमः उदीच्य सामगा शिष्या आसन् पञ्चशतानि वै पौष्यञ्जावन्त्ययोश्चापि तांश्च प्राच्यान् प्रचक्षते लौगाक्षिर्माङ्गलिकुल्यः कुशीदक्कुक्षिरेव च पौष्यञ्जी शिष्या जगृः संहितास्ते शतं शतं कृतो हिरण्यनाभस्य चतुर्विंशति संहिताः शिष्य ऊचे स्वशिष्येभ्यः शेष आपन्त्य आत्मवान् हरिः ॐ तत्सत्।